लक्ष्मीं तनोतु नितराम् इतरानपेक्षम् अङ्घ्रिद्वयं दिनमशाखिशिखा प्रवालम् भैरम्बं मुरुहडम्बरचौर्यनिघ्नं विघ्नाद्रिभेदक्षतधारधुरन्धरं नः। महामहोपाध्यायः दुर्बल प्रभाकर शर्म महाभागः नीलकंठवर्य शिवरामकृष्ण महोदय विद्यानंद महोदय संतोषवर्य वरलक्ष्मी भगिनी समुपस्थिताः सर्वे संस्कृत बांधवा चंपू काव्यानां विषये अहम् किं वदामि इति चिन्तयित्वा आलकवान् तत्र बहवः भागाः इदानीमेव उक्तप्रायाः अतः मया तद्विषये अधिकं वक्तुं किमपि अवशिष्टं नास्ति। तथापि द्वित्राः एव अंशाः यथा अन्यैः उक्ताः यथा महोदयेन नीलकण्ठमहोदयेन उक्तं प्रायः त्रिशतं सार्धत्रिशतं वा चम्पूग्रन्थाः उपलभ्यन्ते मुद्रिताः। इदानीं पद्यकाव्यं वा गद्यकाव्यं वा महत्या संख्यया उपलभ्यन्ते चेदपि चम्पूकाव्यानि तु विरलानि एव। किमर्थं तथा स्यात् कल्पनां कर्तुं शक्नुमः। सर्वे सर्वत्र प्रगल्भाः न भवन्ति, केचन पद्यप्रणयने निपुणाः भवन्ति, ते स्वस्य सामर्थ्यं पद्यरचनायामेव विनियुञ्जते। तादृशाः पद्यकाव्यानि बहूनि रचितवन्तः। अन्ये केचन पद्यलेखने मम तावत् सामर्थ्यं नास्ति, अहं तु गद्यं लिखामि इति चिन्तयित्वा गद्यानि लिखन्ति, तत्रापि प्राचीनं वाङ्मयं स्वीकुर्मः चेत् गद्यकाव्यानि न्यूनानि एव। यथा गद्यं कवीनां निकषं वदन्ति इति भावना आसीत्, तया दृश्या तादृशगद्यस्य लेखनं विरलमेव आसीत्। गद्यलेखनेऽपि चातुरी अपेक्षिता एव। इदानीं कालः कीदृशः आगतः अस्ति इत्युक्ते अस्मद्गुरवः विनोदार्थं वदन्ति स्म, यदि दीर्घा पङ्क्तिः लिख्यते, पङ्क्तिः दीर्घा भवति तथा अस्ति चेत् गद्यम् इत्यर्थः। यदि लघुलघुवाक्यानि एकस्य वाक्यस्य अधस्तात् अन्यद्वाक्यं लिख्यते चेत् एतत् पद्यकाव्यं, पद्यं गद्यम् योगे भेदः। आधुनिकं काव्यम् इति यत् कथ्यते तत्र यानि पद्यानि सन्ति कदाचित् तेषां दर्शनेन अस्माकं मनसि अपि तादृशी एव भावना उत्पन्ना भवति। अत्र किमर्थं पदविभागः कृतः अस्ति? एकस्य शब्दस्य अर्धभागः उपरि अस्ति, अर्धभागः अधः अस्ति, किमर्थं कृतः अस्ति? वैज्ञानिकम् उत्तरं किमपि नास्ति तत्र। छन्दः तत्र कारणं तादृशं किमपि नास्ति, मुक्तच्छन्दः इत्यस्ति। तादृशं सर्वं पश्यामः चेत् तद् गद्यम् इति अथ पद्यम् इति यद्वदन्ति तदपि विश्वसितुं न शक्यम्। अतः एतादृशं विहाय गद्यलेखनं यदस्ति तदपि कठिनमेव। गद्यस्य यानि लक्षणानि उक्तानि सन्ति, ओजस्समासभूयस्त्वम् एतद् गद्यस्य जीवितम् इति यदस्ति, तादृशं लक्षणं रचयित्वा सङ्गृह्य तादृशं लक्षणं रक्षित्वा एव गद्यस्य रचनमपि क्लेशः एव अभवत्। तथापि केचन लिखन्ति स्म, किन्तु एतयोः द्वयोः मेलनं कृत्वा किञ्चित् पद्यं किञ्चित् गद्यम् एतादृशरीत्या कश्चन ग्रन्थः आरब्धश्चेत् अन्तपर्यन्तं तत्रैव नयनं क्लेशः एव आसीत्, न सुकरं निश्चयेन। कुत्र गद्यम् आश्रयणीयं, कुत्र पद्यम् आश्रयणीयम्, एतस्मिन् विषये क्लेशानुभूतः अपि स्यात्। अतः केचन एव चम्पूकाव्यानि रचितवन्तः,
अतः चम्पूकाव्यानां संख्या न्यूना। अन्यः एकः विशेषः विमर्शकैः उक्तः अस्ति, चम्पूकाव्यानां प्रणयनं प्रायः दक्षिणभारते एव अधिकं प्रवृत्तम् इति। उत्तरभारते लिखिताः चम्पूग्रन्थाः अल्पाः एव सन्ति, विशिष्य आन्ध्रदेशस्तु चम्पूकाव्यानां विषये नितरा प्रसिद्धः एव। प्रायः अहं चिन्तयामि देशे यावन्तः चम्पूकाव्यग्रन्थाः उपलभ्यन्ते तेषु भूयान् भागः आन्ध्रदेशादेव प्रकाशितः इति अहं चिन्तयामि। सन्तोषस्य विषयः, कर्णाटकस्य विषयं यदा चिन्तयामि, कर्णाटके एकया दृष्ट्या संस्कृतकवयः अपि न्यूनाः एव। प्राचीनकालात् इतिहासं स्वीकुर्मः चेत् संस्कृतसाहित्ये प्रसिद्धाः कवयः कर्णाटकात् बहवः नागताः, अन्यप्रदेशानां तुलनां कुर्मः चेत्। न सन्ति इति न, महान्तः आसन्नेव, मध्वाचार्याः ते कर्णाटकतः एव सन्ति, ग्रन्थप्रणेतारः अपि सन्ति, एवं तादृशाः बहवः सन्ति एव, तथापि संख्या न्यूना एव। तथापि आधुनिककाले द्वित्राणि नामानि मया स्मरणीयानि चेत्, चम्पूग्रन्थविषये वरदाम्बिकाप्रणयचम्पूः से प्रणयित्री तिरुमलाम्बा, सा अत्यन्तप्रसिद्धा, सर्वैः ज्ञातपूर्वा एव। अहं तमपि कालं परित्यज्य अग्रे आगच्छामि, सद्यः कालिकं कालम् अहम् आगच्छामि चेत्, अस्माभिः दृष्टाः एव पण्डरीनाथाचार्य गलगलीमहोदयः, ते एतेषु वर्षेषु किञ्चित् कतिभ्यः वर्षेभ्यः पूर्वं दिवङ्गताः, तैः शम्भुलिङ्गेश्वरचम्पूः इति कश्चन ग्रन्थः विरचितः आसीत्। कर्णाटके बिजापुरमध्ये बृहन् मठः इति कश्चन मठः अस्ति, तत्र कश्चन स्वामी आसीत्, सन्यासी आसीत्, शम्भुलिङ्गेश्वरः इति। तस्य जीवनम् अत्यन्तं विशिष्टमासीत्, सामान्यपरिवारे जातः सः काशीं गत्वा अध्ययनं कृतवान्, सन्यासं स्वीकृतवान्, अनन्तरं स माता तं बहुधा भवान् गृहस्थः भवतु इति माता बहुधा पीडयति, तथापि सः ततो गत्वा सन्यासी अभवत्। जीवने सिद्धिं प्राप्तवान् सः, तस्य सम्पूर्णं जीवनम् अधिकृत्य अत्यन्तं सुन्दरम् एकं काव्यं तैः लिखितमस्ति, सिद्धलिङ्गेश्वरचम्पूः इति, येन काव्येन साहित्य अकाडेमी प्रशस्तिः प्राप्ता आसीत्, तदहम् अवश्यं स्मरामि। द्वितीयमेकं मया स्मर्तव्यं नाम अस्ति यदुशैलचम्पूः इति एकं काव्यं, कर्णाटके मेलुकोटे इति यत् क्षेत्रमस्ति, मण्ड्यजनपदे मेलुकोटे इति यत् क्षेत्रमस्ति, तत्र भगवान् चलुवनारायणः इति वदन्ति, सः अस्ति, तस्य सम्पूर्णं चरितं, किं कारणं तस्य पर्वतस्य यदुशैलम् इति नाम आगतं, तस्य सम्बन्धः पुराणेषु कुत्र अस्ति, ततः आरभ्य आधुनिककालपर्यन्तं मुसल्मान् शासनकाले अपि सम्बन्धः यः अस्ति, तादृशं किञ्चित् सङ्ग्रहणं कृत्वा सुन्दरमेकं काव्यं रचितमस्ति, यदुशैलचम्पूः इति कश्चन ग्रन्थः अस्ति। अत्र प्रायः तस्मिन् विषयेपि किञ्चित् प्रस्तुतिः भवेत् इति कारणतः अहम् अधिकं न वदामि। पुनः मया यत्र अध्ययनं कृतम्, उडुपिक्षेत्रं, कर्णाटके समुद्रतीरे उडुपि इति क्षेत्रमस्ति, तत्र संस्कृतमहाविद्यालये मया पठितं, तत्र कश्चन विद्वान् आसीत् कन्नराडि विठल उपाध्यायः इति, तेन प्रह्लादचम्पूः इति कश्चन ग्रन्थः रचितः, सुन्दरः ग्रन्थः, प्रह्लादस्य कथा या अन्यत्र लभ्यते तां कथामेव चम्पूरूपेण बहु सम्यक् सः लिखितवान् अस्ति। एवं कथाः लभ्यन्ते, चम्पूग्रन्थाः अपि बहवः निर्मिताः अभवन्, इतोपि बहवः स्युः, मम अध्ययनम् अधिकं नास्ति, अतः अधिकं सङ्ग्रहणं कर्तुं न शक्तवान्। अतः चम्पूकाव्यसम्बन्धे एतावदेव उक्त्वा अन्यत् किञ्चित् कथयितुम् इच्छामि अनुमतिं स्वीकृत्य। इदानीं महोदयेन दोर्बलप्रभाकरशर्मणा विषयः उपस्थापितः एव अस्ति। एतेषु दिनेषु अस्माकं छात्राणां,
अथवा संस्कृत अध्येतॄणाम् अपि मनसि गभीरम् अध्ययनं करणीयम् इति भावना एव न भवति इति तेन यदुक्तम् तदस्माभिरपि प्रतिदिनम् अनुभूयते यद्यपि एतादृशानि शतशः काव्यानि सन्ति एव काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् इति वदन्ति स्म इदानीं वस्तुतः काव्यशास्त्रविनोदः अतीव न्यूनः जातः अस्ति विदुषामध्येपि संस्कृतज्ञानमध्येपि काव्यशास्त्रविनोदः अत्यन्तं न्यूनतां गतः अस्ति सत्यं वक्तव्यं चेत् केचन तु सत्यम् एतदपि वदन्ति इदानीं काव्यशास्त्रविनोदः नास्ति हस्ते दूरभाषां गृहीत्वा तत्रैव विनोदं केवलं प्राप्नुमः इति काव्यादीनां स्पर्शोऽपि न भवति इति तथापि अस्माकं प्राचीनाः आलङ्कारिकाः काव्यानां प्रयोजनानि कानि कानि इति स्पष्टीकृतवन्तः सन्ति मम्मटस्य पद्यं तु प्रसिद्धमस्ति काव्यं यशसे अर्थकृते इत्यादिकम् तत्र काव्यं लिखति चेत् यशः लभ्यते तदिदानीमपि प्रमाणं लभ्यते काव्यं लिखति चेत् अर्थः लभ्यते इति यदुच्यते तद् येषु दिनेषु संस्कृतविद्वान् कोऽपि काव्यं लिखित्वा अर्थं सम्पादितवान् इति मम तु विश्वासः नास्ति तस्मिन् विषये अर्थविदे अर्थकृते काव्यं भवति इति मम तु न भासते शिवेतरक्षते अमङ्गलस्य नाशः भवितुमर्हति अस्तु अङ्गीकुर्मः किन्तु सर्वस्य अपेक्षयापि सर्वप्रयोजनमौलीभूतम् इति मम्मटः स्वयं लिखति परानिर्वृत्ति अत्यन्तं सुखं काव्यस्य सेवनेन अत्यन्तं सुखम् इति यदस्ति अहं चिन्तयामि अस्माकं बालानाम् एतद्विषये शिक्षणदाने वयं समर्थाः न जातः काव्य अध्ययनेन यत् सुखं लभ्यते तद् एतादृशं सुखं लभ्यते एतदर्थम् अनेन क्रमेण अध्ययनं करणीयमिति शिक्षणे वयं समर्थाः न जाताः इति अहं चिन्तयामि यदि सकृत् तद् शिक्षणं प्राप्यते चेत् एतद् सुखं कश्चन अवगच्छति चेत् अनन्तरं सः अन्यत् सर्वमपि सुखं तृणाय मन्येत इति अहं तु चिन्तयामि ह्यः मम पत्नी वदन्नासन् मम मित्रेण केनचित् एकं नूतनं पुस्तकं प्रणीतमस्ति लिखितमस्ति कन्नडभाषया तत् प्रेषितवान् अस्ति सः अहं विमानेन आगमनसमये अत्र अद्य प्रातः अपि तत् पुस्तकं गृहीत्वा एतावन्तम् आनन्दम् अनुभवन्नासम् अहं प्रीत्या वदन्नासं सोपि उदयोन्मुखः कविः इति कथ्यते आधुनिकः मत्पुरतः प्रवृत्तः बालः अहं पत्नी वदन् आसम् मया एषः बालः ताडनीयः इति भासते इत्युक्ते तस्य लेखनं तावत् सुन्दरमस्ति वाक्यशैली तादृशी अस्ति दर्शनेन मम एतावान् सन्तोषः काव्यस्य अवलोकनेन एवं सन्तोषप्राप्तिः भवति किल एतत् कति जनैः प्राप्यते कति जनाः कियत्या गम्भीरशैल्या काव्यस्य अध्ययनं कुर्वन्ति न कुर्वन्ति खलु इति मम अत्यन्तं दुःखस्य विषयः शास्त्राणाम् अध्येतॄणां स्तरः अपि ह्रियमाणः अस्ति तद् कियद् इत्यत्र अहं केवलं दुःखेन उदाहरणद्वयम् अत्र अहं प्रस्तोतुमिच्छामि सद्यःकाले कस्यचित् कस्याश्चित् संस्थायाः तात्कालिकं किञ्चन पदं तन्निमित्तं केषाञ्चित् सन्दर्शनं साक्षात्कारः इण्टर्व्यू करणीयमासीत् आन्लैन् मध्ये आसीत् तत्र साक्षात्कारकर्तृषु अहमपि अन्यतमः अहमेकस्मिन् नगरे तिष्ठामि सः तत्र कुत्रचित् प्रविशति साक्षात्कारस्तु प्रवर्तते तस्य बयोडेटा पश्यामश्चेत् सः महान् बहूनि शास्त्राणि पठितवान् अस्ति डाक्टरेट् पदवी अस्ति कश्चन सम्प्राप्तः सः साहित्यविषये डाक्टरेट् पदवी प्राप्तवान् अस्ति
ममापि विषयः साहित्यमिति कृत्वा मम किञ्चित् कुतूहलम् उत्पन्नम् अहं तं पृष्टवान् काव्येषु नाटकं रम्यम् इति सर्वम् उक्तवान् काव्येषु नाटकं रम्यं तत्र रम्या शकुन्तला इत्यादिकम् उक्तवान् मम महान् सन्तोषः जातः अनन्तरं तं पृष्टवान् भवानपि साहित्यस्य छात्रः अस्ति काव्येषु नाटकं रम्यम् इति सर्वम् उक्तवान् भवान् समीचीनं तत्र श्लोकचतुष्टयम् इत्यस्ति किल कृपया एकं श्लोकं श्रावयति वा इति तं पृष्टवान् सः क्षम्यतां मां न स्मरामि साहित्यविषयम् अधिकृत्य डाक्टरेट् पदवीधरः अस्ति सः वदति काव्येषु नाटकं रम्यं तत्र रम्या शकुन्तला तत्रापि च चतुर्थोऽङ्कः तत्र श्लोकचतुष्टयम् तन्मध्ये एकः श्लोकः उच्यताम् इत्युक्तं चेदपि सः वक्तुं न शक्तः तादृशस्तरः अस्ति साहित्यच्छात्रस्य अन्यदेकम् उदाहरणम् अन्यः कश्चन आगतः तस्य तु संस्कृतपत्रकारिता इति विषये एषा पदवी अस्ति तस्य संस्कृतपत्रकारिता विषये अहं तं पृष्टवान् अतीवसरलतमः प्रश्नः भवेत् इति कृपया संस्कृते प्रसिद्धानां तिसृणां संस्कृतपत्रिकाणां नामानि वदतु सः त्रीणि नामानि वक्तुं न शक्तः तिसृणां संस्कृतपत्रिकाणां नामानि वक्तुं न शक्तः छात्रः यः संस्कृतपत्रकारिताम् अधिकृत्य पदवीं प्राप्तवान् अस्ति अहम् एतद् उदाहरणद्वयम् अत्यन्तं दुःखेन अस्मदीयानां संस्कृतज्ञानां पुरतः केवलम् अहं निवेदयामि वयं वदामः अस्मासु ज्येष्ठाः तादृशाः विद्वांसः आसन् तेषां तादृशं पाण्डित्यम् आसीत् इदानीमपि अस्ति बहुषु किन्तु इदानीन्तनेषु किमर्थं तन्नास्ति यथा महोदयेन उक्तं छात्राणां पठनं तु केवलं परीक्षां पुरस्कृत्य अहमपि यदा यदा समयः लभ्यते बहवः एम् ए छात्राः अस्माकं निकटे आगत्य संस्कृतं पठितुमिच्छन्ति पाठयितुं प्रवृत्तः भवामि चेत् तेषां परीक्षानिमित्तं यः भागः अस्ति तावान् एव भागः पाठनीयः अन्यस्मिन् तेषाम् आसक्तिरेव नास्ति किन्तु मम तु समयः अस्ति कण्डिशन् अस्ति अभिज्ञानशाकुन्तलं पठितुमिच्छति चेत् आरम्भतः अन्तपर्यन्तं पाठयामि श्रोतुमिच्छति चेत् आगच्छति तथा आगच्छति चेदेव पाठयामि न तु अन्यथा किन्तु ते अन्ततो गत्वा आगच्छन्ति अनन्तरं सन्तोषम् अनुभवन्ति किन्तु तेषाम् अपेक्षा का इति चेत् यदस्ति परीक्षानिमित्तं तदेव पठनीयमिति तेषाम् इच्छा एषा स्थितिः सर्वत्रापि दृश्यते संस्कृतक्षेत्रे इति न संस्कृतक्षेत्रेषु विशिष्य एषा स्थितिः अस्ति अत्रापि परिवर्तनम् अस्माभिः करणीयमस्ति संस्कृतसाहित्यविषये चिन्तनं कुर्मः चेत् अहं कदाचित् यदा संस्कृतज्ञाः मिलन्ति अहम् अन्यान् पृच्छामि भवतां मातृभाषाक्षेत्रं पश्यतु संस्कृतभाषाक्षेत्रं पश्यतु कस्मिन् क्षेत्रे अधिकग्रन्थानाम् आधुनिकग्रन्थानां निर्माणं जायमानमस्ति वदन्ति तेलुगुभाषायां बहूनि पुस्तकानि प्रकाश्यन्ते संस्कृते तु वर्षे कदाचित् पञ्चाशत् पुस्तकानि प्रकाशितानि भवेयुः किन्तु तन्मध्येपि संस्कृतज्ञाः गौरवम् अनुभवन्ति आन्ध्रदेशे दशपुस्तकानि कर्णाटके दशपुस्तकानि महाराष्ट्रे दशपुस्तकानि आहत्य सङ्ख्यां स्वीकुर्मः चेत् संस्कृतभाषायामेव बहूनि पुस्तकानि प्रकाश्यन्ते तत् सत्यमेव सन्तोषस्य विषयः किन्तु संस्कृतज्ञेषु मम प्रश्नः किं संस्कृतभाषायां किञ्चन उत्तमं पुस्तकं प्रकाशितं भवति चेत् किं तत् मम अवधानपथम् आगच्छति इदानीं लिख्यमानानि पुस्तकानि यानि सन्ति सुन्दराणि उत्तमानि एव किं संस्कृतज्ञाः कानि पुस्तकानि पठन्ति मम अनुभवः तथा नास्ति अहं बहुत्र संस्कृतशिक्षकान् वदामि प्रायः संस्कृतशिक्षकाः न पठन्ति अहं सर्वत्रापि एतद् वाक्यं वदामि अत्र तु किञ्चित् अध्ययनस्य वातावरणमस्ति शिक्षकाणां प्रशिक्षणं भवति बहुत्र वयं शिक्षकान् पाठयामः
तत्र शिक्षकान् पृच्छामि सद्य काले भवता अधीतं नूतनम् एकं संस्कृतपुस्तकं किं नाम वदतु बहवः न वदन्ति त संस्कृतशिक्षकाणां पठनस्य अभ्यासः एव नास्ति एवं सति किं पुस्तकं प्रकाशितमस्ति नूतनं तस्य अध्ययनम् अस्माभिः करणीयं चिन्तनं करणीयं तादृशाः न सन्ति वा इति पृच्छन्ति चेत् सन्ति द्वित्राणि नामानि केवलं वदामि इदानीं वयम् आधुनिकसञ्चारमाध्यमम् इति वदामः तस्य उपयोगं बहुधा कुर्मः राधावल्लभत्रिपाठिमहोदयः अस्ति यस्य नाम सर्वैः श्रुतमेव स्यात् मम तस्य विषये एतावद् आश्चर्यं भवति सः कुतः प्राप्नोति देशस्य कस्मिन् भागे किं नूतनं पुस्तकं प्रकाशितमस्ति तस्य समीपे अप् टु डेट् सङ्ग्रहणं भवति विषयसङ्ग्रहणं भवति केवलं पुस्तकसङ्ग्रहणं न तत् सम्पूर्णम् अधीत्य इदमित्थम् इति सः कैश्चित् वाक्यैः पुस्तकस्य परिचयं कारयितुं शक्नोति यदि भवतां संशयः अस्ति यूट्यूब् मध्ये पश्यन्तु राधावल्लभत्रिपाठिमहोदयः सः आधुनिकसंस्कृतसाहित्यम् इति प्रतिमासं प्रकाशितानि यानि पुस्तकानि तेषां परिचयं कारयति शतावधानी डाक्टर् रा गणेशः अस्ति कर्णाटकस्य सो एतादृशाः केचन सन्ति हेच् वि नागराजराव् महोदयः इत्यस्ति एतादृशाः केचन सन्ति आधुनिककालेपि संस्कृतसाहित्यं कियत् प्रकाश्यमानमस्ति इति निरन्तरं ते ज्ञानं रक्षन्ति अस्मादृशान् ते पाठयन्ति न्यूनातिन्यूनम् अस्माभिः विषयं ज्ञात्वा केषाञ्चित् वा पठनार्थं प्रयत्नः न करणीयः किं प्रसङ्गवशात् नाम उक्तमिति कारणतः वदामि केवलं मान्यः राधावल्लभत्रिपाठी स्वयमपि लिखति तेन लिखितम् अन्यच्च इति एकं पुस्तकं ताण्डवम् इत्येकं पुस्तकम् अस्मासु केनापि पठितमस्ति वा इति अहं न पृच्छामि वस्तुतः अतिविशिष्टं पुस्तकम् उपन्यासपदवाच्यम् एकं तु अन्यच्च इत्येकं ताण्डवम् इत्येकम् अवश्यं संस्कृतज्ञेन पठनीयमेव मम दृष्ट्या तादृशपुस्तकमस्ति शतावधानिनः डाक्टर् रा गणेशस्य नाम मया इदानीं सङ्कीर्तितं तेन तस्य मित्रेण शशिकिरणः इत्याख्येन मिलित्वा महाब्राह्मणः इति किञ्चन पुस्तकं प्रकाशितमस्ति संस्कृतभारत्या प्रकाशितं तद् कन्नडभाषायां लिखितस्य संस्कृतेन अनुवादः किन्तु अनुवादस्यापि भाषा एवं सुन्दरी अस्ति सामान्यसंस्कृतज्ञः पठित्वा अवगन्तुं नैव शक्यते सम्यक् संस्कृतज्ञानम् आवश्यकम् इदं तु अवश्यं विदुषा प्रत्येकं जनेनापि पठनीयमिति मम विचारः हेच् वि नागराजरावमहोदयस्य एस् एल् भैरप्पमहोदयस्य सार्थः इति ग्रन्थः तस्य संस्कृत अनुवादः अत्यन्तं सुन्दरी भाषा सापि पठितुं योग्या एवं बहवः प्रयत्नाः प्रचलन्ति एव अन्तिमम् उदाहरणार्थम् अहं केवलं नामग्रहपूर्वकमेव वदामि भगिन्या वरलक्ष्म्या सद्यः एव अन्तिमो ब्राह्मणः इति यत् पुस्तकं प्रकाशितमस्ति राणीमहोदयः यः आसीत् आन्ध्रदेशे तस्य पुस्तकस्य संस्कृत अनुवादः भाषा अत्यन्तं रमणीया अस्ति बहुभिः कारणैः मम पुस्तकम् आन्तं न अरोचत अन्ते अर्धादनन्तरं केवलं तत्र विषयः अस्ति कथात्वं न्यूनमस्ति तद् अङ्गीकरोमि तथापि पुस्तकस्य संस्कृतभाषा अत्यन्तं ललिता अस्ति शर्मभिः तत्र लिखितं प्राक्कथनमपि अत्यन्तं समीचीनमस्ति भगिनी पुस्तकं दत्तवती आसीत् सन्तोषेण पठितवान् संस्कृतज्ञेषु अहं तदेव निवेदयितुम् इच्छामि कदाचित् कोऽपि संस्कृतलेखकः प्रीत्या पुस्तकम् आनीय ददाति चेदपि पठत्येव इति नास्ति संस्कृते अस्माभिः अत्र परिवर्तनं करणीयम् अस्माभिरपि अवश्यं पठनीयं न पठन्ति इत्यत्र कारणम् अन्यदपि भवति मम ज्ञानं सामान्यमस्ति महान् जनः कश्चन आगत्य महाकाव्यं ददाति चेत् अहं पठितुं न शक्नोमि निश्चयेन तावत् वदामि तथापि मम रुच्यनुसारेण लिखितं किञ्चित् लिखि प्राप्तं चेदपि तत् पठितुम् अहं प्रवर्ते किम् इति प्रश्नः अस्ति एतद्विषये अस्माभिः सर्वैः चिन्तनं करणीयमस्ति संस्कृतकाव्यानां विषये अस्माभिः पुनश्चिन्तनं करणीयमस्ति संस्कृतसाहित्यस्य विकासः भवेत् विकासः भवेत् इत्युक्ते अध्येतारः अपेक्षितः
मया यत्किंचित् लिखितमस्ति तद् कोऽपि न पठति इति चेत् कोऽपि लेखकः अग्रिमं लेखितुं न उत्सहते यः लिखति तद् कश्चन पठेत् एव किन्तु पठेति इत्युक्ते अहं पुनः लेखकान् उद्दिश्य वदामि लेखकाः वदन्ति मया दश काव्यानि रचितानि सन्ति एकोऽपि न पठितवान् इति वदन्ति अतः अहं वदामि एतद् लेखकः पुनः पाठकः द्वयोर्मध्ये परस्परम् अण्डर्स्टाण्डिङ्ग् आवश्यकम् लेखकः तथा न चिन्तये लेखनमेव मम कर्म अहं लिखामि अन्ये पठन्तु मा वा पठन्तु इत्यस्ति चेत् पुनः अन्यैः न पठितम् इति तेन दुःखं न करणीयं वाचकः या अस्ति सः मम ज्ञानवर्धनार्थम् अहं पठामि पठितुमिच्छामि अतः लेखकः तदनुकूलया भाषया लिखेत् सामान्यः वाचकः यः पठति सः यथा अवगच्छेत् तथा लिखति चेत् निश्चयेन वाचकाः सन्ति एव प्रसङ्गवशात् अहम् अन्तिमम् उदाहरणम् उक्त्वा केवलम् अहं विरमामि सामान्यतः संस्कृतभाषया संस्कृतभारत्या अतीवसरलया भाषया पुस्तकं प्रकाश्यते अस्माकं भाषा अत्यन्तं सरला सारल्यं भवेत् सौन्दर्यं न भवेत् इति नास्ति सारल्यमपि भवेत् सौन्दर्यमपि भवेत् इति अस्माकं यत्नः तत्र अतीव सरला भाषा अस्माकं वाचकाः के सामान्याः ये सम्भाषणशिबिरादि कारणतः संस्कृतं पठित्वा अग्रे आगताः तेषां निमित्तं पठनसाहित्यम् अपेक्षितं तदर्थं वयं साहित्यं सृजामः तद्बुद्ध्या अस्माभिः तादृशी भाषा रक्ष्यते अनेन जनेन किञ्चन पुस्तकं प्रकाशितमासीत् तस्य विषये कश्चन महान् विद्वान् आक्षेपं कृतवान् आसीत् बहु उत्तमम् अस्ति अनुवादः समीचीनः अस्ति किन्तु भाषा अत्यन्तं सरला अस्ति संस्कृतम् एवं न भवेत् इति तस्य धारणा आसीत् किन्तु अहम् एतदेव निवेदितवान् महोदय मम पाठकास्तु बालाः इत्यनेन अन्यशास्त्रं सर्वं जानन्ति अन्येषु विषयेषु प्रगल्भाः सन्ति संस्कृतविषये बालाः मम लेखनसमये एते बालाः एव मम नेत्रयोः पुरतः भवन्ति अतः यत्किञ्चित् मम अहं लिखामि तत्र संस्कृतभारत्या यत्किञ्चित् प्रकाश्यते चेत् सहस्राधिकप्रतिकृतयः अस्माभिः प्रकाश्यन्ते पठितारः सन्ति किमर्थं पठन्ति सरला भाषा एतदपि मनसि निधाय लेखकैरपि यत्नः करणीयः पाठकैरपि प्रयत्नः करणीयः आहत्य काव्यम् इति यदस्ति अस्माकं लक्ष्यं तदेव सम्भाषणतः वयं शास्त्रपर्यन्तं गच्छेम सम्भाषणं शास्त्रम् अनयोर्मध्ये काव्यं तिष्ठति तत्सम्भाषणस्य अभ्यासं कृत्वा ततः काव्यं पठित्वा अन्ते सः शास्त्रपर्यन्तं गच्छति यथा शर्वविरुक्तं तैः चम्पूरामायणम् आरम्भे पठितमिति ममापि काव्यस्य अध्ययने आसक्तेः कारणं चम्पूरामायणमेव अहं प्रथमं चम्पूरामायणस्य बालकाण्डं मम गुरुमुखात् श्रुतवान् तस्य इदानीमपि मम स्मरणमस्ति तदेव चम्पूरामायणविषये कदाचित् किञ्चित् वक्तव्यं भवेत् चेत् अहं किञ्चित् सङ्गृह्य आनीतवान् आसम् किन्तु बालक चम्पूरामायणं पश्यन्ति चेत् चम्पूरामायणे उत्तमश्लोकः कः इति भवन्तः द्रष्टुं यदि गच्छन्ति किं त्यक्तव्यम् इत्येव निश्चयेन भवेत् अस्मात् कः बालः त्यक्तव्यः इति न ज्ञायते पद्यमावत् गद्यमावत् तावत् सुन्दरम् एतत् काव्यमस्ति एतादृशकाव्यानां विषये अस्माकं छात्राणां मनसि रुचि उत्पादनम् अस्माभिः करणीयम् अस्माकम् अनन्तरजाः काव्यानामपि सेवनम् अवश्यं यथा कुर्युः तथा करणम् अस्माकमेव उत्तरदायित्वमस्ति वयं तु सम्भाषणादिषु कार्येषु एव व्यग्राः अत्र वर्तमानाः तान् अस्मान् अत्र आनीय एतादृशकार्यक्रमे एकम् अवसरं ये कल्पितवन्तः तेभ्यः सर्वेभ्यः अहं धन्यवादान् समर्प्य विरमामि नमस्कारः